भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यसेम देवहितं यदायुः। ॐ देवाः वै स्वर्गं लोकमायस्ते रुद्रमपृच्छन् को भगवानिति सोऽब्रवीदहमेकप्रथममासवर्तामि भविष्यामि च नान्यकश्चिन्मत्तो व्यतिरक्त इति। सोऽन्तरादन्तरं प्राविशत् दितस्तान्तरं प्राविशत् सोऽहं नित्यानित्यो व्यक्ताव्यक्तो ब्रह्मा ब्रह्माहं प्राञ्च प्रत्यञ्चोऽहं दक्षिणाञ्च दञ्चोऽहम् अधश्चोर्धं चाहं दिशश्च प्रतिदश्चाहं पुमान् पुमान् स्त्रियश्चाहं गायत्र्यहं सावित्र्यहं त्रिष्टुप् जगत्यनुष्टुप् चाहं छन्दोऽहं गार्हपत्यो दक्षिणाग्निराहवनीयोऽहं सत्योऽहं गौरहं गौर्यहमृगहं यजुरहं सामहमथर्वाङ्गिरसोऽहं ज्येष्ठोऽहं श्रेष्ठोऽहं वरिष्ठोऽहं मापोऽहं तेजोऽहं गुह्योऽहमरण्योऽक्षरमहम् अक्षरमहं पुष्करमहं पवित्रमामुग्रं च मद्यं च बहिश्च पुरस्ताज्ज्योतिरित्यहमेव सर्वेभ्यो मामेव स सर्वः मां यो मां वेद स सर्वान् देवान् वेद सर्वांश्च वेदान् साङ्गानपि ब्रह्मब्राह्मणैश्च गां गोभिर्ब्रह्मणान् ब्राह्मणेन अविर्हविषा आयुरायुषा सत्येन सत्यं धर्मेण धर्मं तर्पयामि स्वेन तेजसा। ततो ह वै ते देवा रुद्रमपृच्छन् ते देवा रुद्रमपश्यन् ते देवा रुद्रमध्यायन् ततो देवा ऊर्ध्वबाहवो रुद्रं स्तुन्वन्ति। ॐ यो वै रुद्रस्य भगवान् यस्य ब्रह्मा तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यस्य विष्णुस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यस्य स्कन्दस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यस्येन्द्रस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यस्याग्निस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यस्य वायुस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यस्य सूर्यस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यस्य सोमस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् ये चाष्टौ ग्रहास्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् ये चाष्टौ प्रतिग्रहास्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यस्य भूस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यस्य भुवस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यस्य स्वस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यस्य महस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् या च पृथिवी तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यच्चान्तरिक्षं तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् या च द्यौस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यश्चापस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यच्च तेजस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यश्च कालस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यश्च यमस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यश्च मृत्युस्तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यच्चामृतं तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यच्चाकाशं तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यच्च विश्वं तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यच्च स्थूलं तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यच्च सूक्ष्मं तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यच्च शुक्लं तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यच्च कृष्णं तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यच्च कृष्णं तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यच्च तस्मै वै नमो नमः। यो वै रुद्रस्य भगवान् यच्च सर्वं तस्मै वै नमो नमः। भूस्ते आधिर्मध्यं भुवस्ते स्वस्ते शीर्षं विश्वरूपोऽसि ब्रह्मैकस्त्वं द्विधा त्रिधा वृद्धिस्त्वं शान्तिस्त्वं पुष्टिस्त्वं हुतमहुतं दत्तमदत्तं सर्वमसर्वं विश्वमविश्वं कृतमकृतं परमपरं परायणं च त्वाम् अपाम सोममृता भूमा गन्म ज्योतिर्विदाम देवान्। किन्नूनमस्माकं कृण्वरादति किमु भूर्तिरमृतमार्तस्य सोमसूर्यपुरस्ताशोक्ष्मः पुरुषः सर्वं जगद्धितं वा एतदक्षरं प्राजापत्यं सौम्यं सूक्ष्मं पुरुषं ग्राह्यमग्राह्येण भावं भावेन सौम्यं सौम्येन सूक्ष्मं सूक्ष्मेण वायव्यं वायव्येन ग्रसति तस्मै वै महाग्रासाय वै नमो नमः। हृदिस्था देवताः सर्वा हृदि प्राणाः प्रतिष्ठिताः हृदि तमसि यो नित्यं तिस्रो मात्रा परस्तुषः तस्योत्तरतः शिरो दक्षिणतः पादौ य उत्तरतः स ओंकारः य ओंकारः स प्रणवः य प्रणवः स सर्वव्यापी यः सर्वव्यापी सोऽन्तः योऽन्तस्तत्तारं यत्तारं तच्छुक्लं यच्छुक्लं तत्सूक्ष्मं यत्सूक्ष्मं तद्वैद्युतं यद्वैद्युतं तत्परं ब्रह्म यत्परं ब्रह्म य स एकः य एकः स रुद्रः यो रुद्रः स ईशानः य ईशानः स भगवान् महेश्वरः। अथ कस्मादुच्यत ओंकारो यस्मादुच्चार्यमाण एव प्राणान्ऊर्ध्वमुत्क्रामयति तस्मादुच्यते ओंकारः। अथ कस्मादुच्यते प्रणवः यस्मादुच्चार्यमाण एव ऋग्यजुषामथर्वाङ्गिरसं ब्रह्म ब्राह्मणेभ्य प्राणामयति नामयति च तस्मादुच्यते प्रणवः। अथ कस्मादुच्यते सर्वव्यापी यस्मादुच्चार्यमाण एव सर्वान् लोकान् व्याप्नोति स्नेहो यथा फललपिण्डमिव शान्तरूपमोतप्रोतमनुव्याप्तो व्यतिशक्तश्च तस्मादुच्यते सर्वव्यापी। अथ कस्मादुच्यते अनन्तो यस्मादुच्चार्यमाण एव तीर्यकूर्धग्मदस्तास्यान्तो नोपलभ्यते तस्मादुच्यते अनन्तः। अथ कस्मादुच्यते तारं यस्मादुच्चार्यमाण एव गर्भ जन्म व्याधि जरा मरण संसार महाभयात् तारयति त्रायते च तस्मादुच्यते तारम्। अथ कस्मादुच्यते शुक्लं यस्मादुच्चार्यमाण एव क्लन्दते क्लामयति च तस्मादुच्यते शुक्लम्। अथ कस्मादुच्यते सूक्ष्मं यस्मादुच्चार्यमाण एव सूक्ष्मो भूत्वा शरीराण्यधितिष्ठति सर्वाणि चाङ्गान्यभिमृशति तस्मादुच्यते सूक्ष्मम्। अथ कस्मादुच्यते वैद्युतं यस्मादुच्चार्यमाण एव व्यक्ते महति तमसि द्योतयति तस्मादुच्यते वैद्युतम्। अथ कस्मादुच्यते परं ब्रह्म यस्मात् परमपरम्परायणं च बृहत् बृहता बृंहयति तस्मादुच्यते परं ब्रह्म। अथ कस्मादुच्यते एकः यः सर्वान् प्राणान् संभक्ष्य संभक्षणेन च संसृजति विसृजति तीर्थमेके व्रजन्ति तीर्थमेके दक्षिणा प्रत्यञ्च उदञ्च प्राञ्च विभ्रजन्तेके सर्वेषामिह संगतिः साकं स एकभूतस्तरति प्रजानां तस्मादुच्यते एकः। अथ कस्मादुच्यते रुद्रः यस्मादृषिभिर्नान्यैर्भक्तैर्दुतमस्य रूपमुपलभ्यते तस्मादुच्यते रुद्रः। अथ कस्मादुच्यते ईशानः यः सर्वान् देवान् ईशते ईशानिभिर्जननिभिश्च शक्तिभिः अभित्वा सूरनो नमो दुग्धा इव धेनवः ईशानमस्य जगतः सर्वदृशमीशानमिन्द्रतस्तु स इति तस्मादुच्यते ईशानः। अथ कस्मादुच्यते भगवान् महेश्वरः यस्माद् भक्तान् ज्ञानेन भजन्त्यनुगृह्णाति च वाचं संसृजति विसृजति च सर्वान् भावान् परित्यज्यात्मज्ञानेन योगैश्वर्येण महति महीयते तस्मादुच्यते भगवान् महेश्वरः। तदेतद्रुद्रचरितम् एषो ह देवः प्रदिशोऽनु सर्वाः पूर्वो ह जातः स उगर्भे अन्तः स एव जातः स जनिष्यमाणः प्रत्यङ्गजनास्तिष्ठति सर्वतो मुखः एको रुद्रो न द्वितीयाय तस्मै य इमान् लोकान्नीशत ईशनीभिः प्रत्यङ्गजना तिष्ठति सञ्चकोऽन्तान्तकाले संसृज्य विश्वा भुवनानि गुप्ता यो योनिं योनिदधिष्ठिस्तत्येको येनेदं सर्वं विचरति सर्वं तमीशानं वरदं देवमीड्यं विचाय्येवां शान्तिमत्यन्तमेति क्षमां हित्वा हेतुजालस्य मूलं बुद्ध्या संचितं स्थापयित्वा रुद्रे रुद्रमेकत्वमाहुः शाश्वतं वै पुराणविषमूर्जेण पशवोऽनुनामयन्तं मृत्युपाशान् तदेतेनात्मन्येतेनार्धचतुर्थेन मात्रेण शान्तिं संसृजति पशुपाशविमोक्षणाम्। या सा प्रथमा मात्रा ब्रह्मदेवत्या रक्तावरणेन ध्यायन्ते। नित्यं स गच्छेत् ब्रह्मपदं। या सा द्वितीया मात्रा विष्णुदेवत्या कृष्णावर्णेन यस्तां ध्यायते नित्यं स गच्छेत् वैष्णवं पदं। या सा तृतीया मात्रा ईशानदेवत्या कपिलावर्णेन यस्तां ध्यायते नित्यं स गच्छेद्दैशानं पदं। या सार्धचतुर्थी मात्रा सर्वदेवाद्वैत्यभूताखं विचरति शुद्धस्फटिकसन्निभावर्णेन यस्तां ध्यायते नित्यं स गच्छेत् पदमनामयं। तदेतदुपासितमुनयो वाग्वदन्ति न तस्य ग्रहणमयं पन्था विहित उत्तरेण येन देवा यान्ति येन पितरो येन ऋषय परमपरम्परायणं चेति। बालाग्रमात्रं हृदयस्थमध्ये विश्वं देवं जातरूपं वरेण्यं तमात्मास्तं येन पश्यन्ति धीरास्तेषां शान्तिर्भवति नेतरेषाम्। यस्मिन् क्रोधं यां च तिष्ठां क्षमां चाक्षमां हित्वा हेतुजालस्य मूलं बुद्ध्या संचितं स्थापयित्वा तु रुद्रे रुद्रमेकत्वमाहुः। रुद्रो हि शाश्वतेन वै पुराणेनेशमूर्जेण तपता नियन्ता। अग्निरिति भस्म वायुरिति भस्म जलमिति भस्म स्थलमिति भस्म व्योमेति भस्म सर्वं वायुदं भस्म मन एतानि चक्षुंषि यस्मात् व्रतमिदं पाशुपतं यद्भस्मनाङ्गानि संस्पृशे तस्मात् ब्रह्म तदेतत् पाशुपतं पशुपाशविमोक्षणाय। योऽग्नौ रुद्रो यप्सन्तर्यौषधिर्विरुदा विवेश य इमां विश्वा भुवानानि चक्लृपे तस्मै रुद्राय नमोऽस्तोऽग्नये। यो रुद्रोऽग्नौ यो रुद्रोऽप्सन्तर्यो रुद्रौषधिर्विरुदा विवेश यो रुद्र इमा विश्वा भुवनानि चक्लृपे तस्मै रुद्राय वै नमो नमः। यो रुद्रोऽप्सु यो रुद्रौषधीषु यो रुद्रो वनस्पतिषु येन रुद्रेण जगदूर्ध्वं धारितं पृथिवी द्विधा त्रिधा धर्ता धारिता नागा येऽन्तरिक्षे तस्मै रुद्राय वै नमो नमः। मूर्धानमस्य संसेव्याप्यथर्वा हृदयं च यात् मस्तिदात्मूर्ध्वं प्रेरयत्यवमानो अधिशीर्षतः तद्वाथर्वणशिरो देवकोशो समुज्झितः तत्प्राणो विरक्षति शिरोमन्तमथो मनः। न च दिवो देवजनेन गुप्ता न चान्तरिक्षाणि न च भूमयिमाः यस्मिन्निदं सर्वमोतप्रोतं तस्मादनन्यं परं किञ्च नास्ति न तस्मात् पूर्वं न परं तदस्ति न भूतं नोत भव्यं यदासीत्। सहस्रपादेकमूर्ध्ना व्याप्तं स एवेदमावरिवर्ति भूतम्। अक्षरात् संजायते कालः कालात् व्यापक उच्यते व्यापको हि भगवान् रुद्रो भोगायमानो यदा सेते रुद्रस्तदा संहार्यते प्रजाः। उच्छसि जयतमो भवति तपसा आपो सङ्गुल्यामथिते मथितं शिशिरे शिशिरं मथ्यमानं फेण्डं फेनं भवति फेनादण्डं भवत्यण्डात् ब्रह्मा भवति ब्रह्मणो वायु वायोरोङ्कार ओङ्कारात् सावित्री सावित्र्या गायत्री गायत्र्या लोका भवन्ति। अर्चयन्ति तपः सत्यं मधुक्षरन्ति यद्ध्रुवं तम् एतद्धि परमं तपव्यापो ज्योतिर्षोवृतं ब्रह्मभोर्भुवस्वरों नम इति। य इदमथर्वशिरो ब्रह्मणो अधीते अश्रोत्रियो श्रोत्रियो भवति अनुपनीतोपनीतो भवति सोऽग्निपूतो भवति स वायुपूतो भवति स सूर्यपूतो भवति स सोमपूतो भवति स सत्यपूतो भवति स सर्वपूतो भवति स सर्वैर्देवैर्ज्ञातो भवति स सर्वैर्वेदैरनुज्ञातो भवति स सर्वेषु तीर्थेषु स्नातो भवति तेन सर्वैः कृतविरिष्टितं भवति। गायत्र्या षष्टिसहस्राणि जप्तानि भवन्ति। इतिहासपुराणानां रुद्राणां शतसहस्राणि जप्तानि भवन्ति। प्रणवानामयुतं जप्तं भवति। स चक्षुषः पङ्क्तिं पुनाति सप्तमात् पुरुषयुगान् पुनातीत्याह भगवान् अथर्वशिरः। सकृज्जप्तैव शुचिः सपूतकर्मण्यो भवति। द्वितीयं जप्ता गणाधिपत्यमवाप्नोति। तृतीयं जप्तैवमेवानुप्रविशत्यों सत्यों सत्यों सत्यम् इत्युपनिषत्। हरिः ओम्। भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः। ॐ शान्तिः शान्तिः शान्तिः।